नमस्कारः, स्वागतं भवतां सर्वेषाम् अस्मिन् ज्योतिषगणित विषये। अद्य वयं स्नातकोत्तर पाठ्यक्रमस्य ज्योतिषगणित विषये पञ्चदशं पत्रं पठिष्यामः। एतत् पञ्चदशं पत्रं रेखागणित विषयावलम्बितं, त्रिकोणमिति विषयावलम्बितं, गोली रेखागणित विषयावलम्बितं च वर्तते। एषः द्वाविंशात्मकः पाठः अस्ति। तत्र वयं सरलत्रिकोणमितेः षष्ठम् अध्यायं सप्तमम् अध्यायं च पठिष्यामः। अस्य सरलत्रिकोणमितेः षष्ठ सप्ताध्याययोः माध्यमेन वयं किं किं ज्ञास्यामः तदिदानीं वच्मिहम्। खलु अस्य पाठस्य अध्ययनेन वयं कोणीय ज्यामानात् कोणमानं कर्तुं सक्षमः भविष्यामः, स्पर्शरेखा ज्ञानं कर्तुं शक्नुमः, तस्माच्च सम्बन्धकोणज्ञानं कर्तुं सक्षमः भविष्यामः, चापयोः अन्तस्य ज्यासाधयितुमपि वयं कुशलः भविष्यामः, योगकोणस्य स्पर्शरेखा ज्ञानाय अपि वयं क्षेत्रदर्शनं कर्तुं सक्षमः भविष्यामः। इदानीम् अस्य विषयस्य परिचयः समुपस्थाप्यते। तत्र त्रिकोणमितिसम्बन्धेन कोणीयज्यामानात् कोणात्मकं मानमपि अस्मिन् अध्याये वर्णितमस्ति। चापयोः अन्तर्ज्ञानार्थं तदन्तरवशात् गणितीयसाधनमपि अत्र उल्लिखितं वर्तते। चापयोः अन्तरस्य साधनं ग्रन्थोक्तरीत्या कथं भवति तथा च सर्वमपि समाद्वतम् अत्र विद्यते। स्पर्शरेखाश्रितविविधमानादीनां च परीक्षणार्थं योगकोणस्य व्यवहारज्ञानार्थं च इदं सर्वथा आवश्यकं भवति। तत्र त्रिंशत् प्रश्नो भवति। कोणज्यादीनां ज्ञानात् कोणस्य साधारणमानज्ञानायोपायाः। तत्र उच्यते, परिभाषया इदं स्पष्टं यत् कोणज्ञाने कोणज्याज्ञानम् स्पष्टमेव। अस्य विपरीतकथनम् अर्थात् कोणज्याज्ञाने कोणमानम् स्पष्टमिति न शुद्धम्। यतोहि कस्याः अपि ज्यायाः कोणमानं नैकं स्थिरं भवति, यथा कल्पते त्रिंशत् अंशात्मकं मानम्, एक पञ्चाशत् अधिकं शतमानं, नवत्यधिकं त्रिशतमानं, दशाधिकं द्विशतमानम्। एतेषाम् अंशानां ज्या तु अर्धभाग एतत् तुल्य, अतः एकः यदा द्विधा विभज्यते ज्या स्वरूप दर्शनेन नैतत् कथनं कठिनम्। यदि इयं ज्या त्रिंशत् अंशात्मिका उत वा पञ्चाशत् अधिक शत अंशात्मिका अथवा नवत्यधिक त्रिशत अंशात्मिका अथवा दशाधिक द्विशत अंशानां, अत्र केवलम् एतदेव कथयितुं शक्यते यदेभ्यः किमपि मानं निर्दिष्ट जीवाया अस्ति। एवमेव कोटिज्या स्पर्शरेखा वा निर्दिष्टा भवतु, तद्वशेन निश्चितं कोणज्ञानं दुर्धमेव। अतः केवलं ज्यादीनां ज्ञानात् निश्चित कोणज्ञानं संशयास्पदं भवति। अत्र कल्पितं यत् अस्ति तद्भवन्तः ध्यानेन दृष्ट्वा ज्ञानं प्राप्तुं शक्नुवन्ति। अतः इदानीम् अग्रे एकत्रिंशत् मध्ये गच्छामः। तत्र उच्यते, कस्याश्चित् जीवायाः सरलकोणज्ञानाय एकः नियमः भवति। कल्पिताम् आओपा कश्चित् एकः कोणः अस्ति, यस्य जीवा ज्ञाता, अतः कोणश्च ई इत्यनेन द्योत्यते। ओ आरेखोपरि पामालम्बः कार्यः तदा मो मा बिन्दुपर्यन्तं वर्धनीया। अत्र ओ मो तथा मा प इत्यस्य तुल्या समानान्तरा च रचनीया, यथावृत्ते भवन्तः पश्यन्ति। तत्र आ यदा भ्रमन्ति ओपारेखा, ओपा वा ओपा स्थितौ नहि अन्यस्थितौ भवेत् तदा रचितकोणयोः ज्या निर्दिष्टज्या तुल्या। यदा भ्रमन्ति रेखा ओपा स्थितौ तदैकं पूर्णभ्रमणं सम्पाद्य ई कोणम् उत्पादितवती, अर्थात् एषः कोणः कीदृशं भविष्यति तद्द्रष्टुं शक्नुवन्ति। एवमेव इदानीं वयम् अग्रे गच्छामः। तत्र द्वात्रिंशत् मध्ये उक्तमस्ति, विदितकोटिज्यायाः साधारणरूपेण कोणस्य मानस्य आनयनं। कल्प्यते आओपा समः भवति ई कोणः, यस्य कोटिज्या विदिता अस्ति वयं पूर्वतः जानीमः। ओ आरेखोपरि पमालम्बः कार्यः, स च प चिह्नपर्यन्तं वर्धनीयं, यत्र मा पमा समः भवेत्, यथा एतत् वृत्तं भवन्तः पश्यन्तु। तत्र यदा भ्रमन्ति रेखा ओपा
वा ओपा वा ओपा स्थितौ नहि अन्यस्याम स्थितौ भवेत् तदा रचित कोणस्य कोटिज्या प्रदत्त कोटिज्यायाः तुल्या भवति। एवं तद्भवन्तः सर्वं दृष्ट्वा शनैः शनैः तस्य ज्ञानं प्राप्स्यन्ति। अग्रे उच्यते ज्ञातस्पर्शरेखायाः सार्वत्रिक कोणं कोणस्य आनयनं कल्पते आओपा ई कोणेन तुल्यः यस्य स्पर्शरेखा विदिता अस्ति पाओ रेखा पचिह्न पर्यन्तं वर्धनीया तथा ओमा रेखोपरि पामा लम्बः कर्तव्यः यथा एतद् वृत्तमस्ति आओपा आओपा कोणयोः स्पर्शरेखा तुल्या तथा आओपा कोणः पाई तत्र यदा ई इति युज्यते तदा तस्य ज्ञानं भवति। अथ यदा भ्रमन्ति त्रिज्या रेखा ओपा स्थितौ तदेयं पूर्णभ्रमणं सम्पाद्य ई कोणं रचितवती। एते सर्वे अंशाः भवन्तः ध्यानेन दृष्ट्वा अवगन्तुं शक्नुवन्ति। इदानीं वयं सप्तमाध्यायं पठिष्यामः। तत्र उच्यते चतुस्त्रिंशे प्रश्ने चतुस्त्रिंशात्मके प्रश्ने इतः पूर्वं यस्य कस्यापि स्वतन्त्रकोणस्य ज्यायादयः साधिताः इदानीं स्वतन्त्रकोणयोः योगस्य वियोगस्य वा ज्यादयः साध्यन्ते। छात्रैः इदं सर्वदा स्मर्तव्यं किं तत् यत्कोणयोः योगस्य अन्तरस्य वा ज्यादयः स्वतन्त्रयोः तयोः ज्यादीनां योगस्य अन्तरस्य वा तुल्यं न भवति। यथा ज्या अस्ति आ इत्यत्र वा योज्यते तत्समो भवति ज्या वा कथमपि नहि भवति। एवं तर्हि एतस्य सर्वेष एतेषां समेषां स्वरूपम् इदानीं भवन्तः वृत्ते गणितीयकार्ये द्रष्टुं शक्नुवन्ति। ओना रेखायां कमपि पबिन्दुं गृहीत्वा ओला ओमा रेखयोः उपरि पक परलम्बौ क्रमतौ विधेयौ एवं रबिन्दोः ओला पक रेखयोः उपरि च क्रमतः रस रट लम्बौ कार्यौ तदा परिभाषानुसारेण एतत् स्वरूपं निर्मितं भवति। अथेदानीं चापयोः अन्तरश्च ज्या कोटिज्या च साध्यते। तत् कथं तत्र ज्या आब समो भवति ज्या आ कोज्या वा ज्या वा कोज्या आ तथा कोज्या आब समो भवति कोज्या आ कोज्या वा इत्यत्र यदा ज्याया योज्यते ज्या वा कल्पते कोणः लाओ मा समो भवति आ तथा कोणः माओ ना समो भवति वा तदा लाओ ना कोणः समो भवति आ वा इति एकं वृत्तं दर्शितमस्ति। ओना रेखायां कमपि पबिन्दुं गृहीत्वा ओला ओमा रेखयोः उपरि क्रमतः क्रमशः पक परलम्बौ कार्यौ एवं ओला कप रेखयोः उपरि क्रमशः रस अथवा रट लम्बौ कार्यौ तदा परिभाषा स्वरूपत्वात् ज्या इत्यस्य एतत् स्वरूपं समक्षे भवताम् आयाति। भवन्तः तत् पश्यन्तु। अत्रेदं स्मर्तव्यं यत् पूर्वोपपत्ति अव अ इत्यत्र वा यदि योज्यते एषां मानानि 90% अल्पानि स्वीकृत्य साधितानि परञ्च अवा कोणयोः योगस्य 90% पूर्वोक्तसिद्धान्त एव दृढीभूतो भवति केवलं क्षेत्रसंस्थानि अन्यथा भवति। यस्यां कस्यामपि स्थितौ केवलम् इयमेव भिन्नता यत् लम्बः कुत्रापि रेखायां पतति कुत्रचित् स्थितौ वर्धितरेखोपरि पतति तादृश्यां स्थितौ एतादृशी क्षेत्ररचना भवति या क्षेत्ररचना भवतां समक्षे अत्र दृश्यते। भवन्तः एतद्ध्यानेन दृष्ट्वा अवगन्तुं शक्नुवन्ति। कल्प्यते का ओ डा कोणः समः भवति आ तथा डा ओ ई कोणः डा ओ ई समः भवति वा तदा कोणः का ओ ई समः भविष्यति आ इत्यत्र यदा वा योज्यते ओ ई रेखायां कुत्रापि पबिन्दुं गृहीत्वा तस्मात् बिन्दोः वर्धित क ओ रेखोपरि पमालम्बः कार्यः तथा ओडा रेखोपरि प न लम्बः कार्यः तथा पामा रेखोपरि न र लम्बः एवं ओका रेखोपरि न क लम्बश्च कार्यः तदा न प र कोणस्य कोटिः प न र कोणः भविष्यति। एतत् गणितीयं कार्यं भवन्तः तत् पश्यन्तु। इदानीं वयं 35 प्रश्नं पठामः। कल्पते रूपव्यासार्धे अकोणस्य ज्या समः ज्या आ तस्य स्वरूपम् एतत् अत्र ज्या इत्यस्य स्वरूपम् एतत् आ चाप अतः ज्या आ इत्यस्य स्वरूपम् एतत् अतः इदं स्पष्टं यच्चाप ज्या त्रिज्या विभक्ता तच्चाप कोणज्या भवति रूपव्यासार्धे एवमेव रूपव्यासार्धे कोणद्वययोगान्तरज्या एवं भविष्यति।
अत्र कोणस्थाने चापस्य ग्रहणेन तन्मानोत्थापनेन च ततो ज्याचाप इत्यस्य स्वरूपम् एवं भविष्यति। ततोनुपातः यदि रूपव्यासार्धे इयं ज्या तदा त्रिज्याव्यासार्धे कियत् लब्ध अभीष्ट त्रिज्याव्यासार्धे चाप योगांतरज्या योगांतरस्य ज्या समः ज्या च एतत् स्वरूपं भविष्यति। अनेन उपपन्नं भास्करीयं सूत्रं तत् अवश्यमेव द्रष्टव्यम्। चापयोः इष्टयोः दौर्ज्ये मिथः कोडिज्य काहते त्रिज्या भक्ते तयोः ऐक्यं स्याच्चापैक्यस्य दौर्ज्यका। चापांतरस्य जीवा स्यात् तयोरंतर संमिता एवं रूपव्यासार्धे कोज्या स्वरूपम् एतत् कोज्या कोज्या का इत्यस्य स्वरूपम् एतत्। ततोनुपातः यदि रूपव्यासार्धे इयं कोटिज्या तदेष्ट त्रिज्या व्यासार्धे कियत् लब्ध अभीष्ट त्रिज्या व्यासार्धे चापैक्यांतरस्य कोटिज्यायाः स्वरूपम् एतत्। अनेन अवतरत इदं कमलाकरस्य पद्यम्। दोर्ज्ययोः कोटिमौर्व्योश्च घातौ त्रिज्योद्धृतौ तयोः वियोग योगौ जीवेः तः तश्चापैक्यांतर कोटिजे। अनुमानं क्रियते अत्र कोणीय योगांतरज्या कोटिज्याः ज्यातः तथा चापीय योगांतरज्या कोटिज्या स्वरूपात् एव इदं स्फुटं यत् कस्मिंश्चित् त्रिकोणमितिके रासौ समीकरणे वा कोणिज्यादिषु त्रिहरे दत्ते ताः कोणीय ज्यादयश्चापीया भवन्ति। इदानीं षड्त्रिंशत् प्रश्नं पठामः। इदानीं कोणीय योगस्य अंतरस्य च स्पर्शरेखा साध्यते तस्य स्वरूपम् एतत् तद्भवन्त ध्यानेन दृष्ट्वा अवगच्छन्तु। योगकोणस्य स्पर्शरेखा ज्ञानाय क्षेत्रगतोपपत्तिः कल्पताम् कोणः लाओ मा समः भवति आ तथा कोणः माओ न समः भवति वा तदा कोणः लाओ न समः भवति आ इत्यत्र यदा वा योज्यते। ओन रेखायां क्वापि पबिन्दुं मत्वा प क प र लम्बौ क्रमशः ओला ओमा रेखोपरि निपातनीयौ। र स र ट लम्बौ च क्रमशः ओला प क रेखोपरि निपातनीयौ। एतत् स्वरूपं भवन्तः द्रष्टुं शक्नुवन्ति। तत्र सप्तत्रिंशात्मकः यः प्रश्नः अस्ति तदिदानीम् अहं वच्मि। अथ कोणयोगान्तरस्य च कोटिस्पर्शरेखानयनं क्रियते तत्र गणितीयं स्वरूपं कीदृशमस्ति अनयैव दिशा कोऽस्ति इत्यस्य स्वरूपं कीदृशमस्ति तद्भवन्तः द्रष्टुं शक्नुवन्ति। अष्टत्रिंशत् प्रश्ने उक्तमस्ति कोणत्रयाणां योगज्या साध्यते कथं तद्यथा इदानीं पश्यन्तु। ज्या आवाक इत्यनेन योज्यते तत्समो भवति आवाक इति स्वरूपम्। तत्र ज्या इत्यस्य स्वरूपं कीदृशं ज्या आ इत्यस्य स्वरूपं कीदृशं कोज्या आ इत्यस्य स्वरूपं कीदृशं तद्भवन्तः द्रष्टुं शक्नुवन्ति। इदानीं कोणत्रयाणां योगस्पर्शरेखा साध्यते तत् इस्पा इत्यस्य स्वरूपम् अत्र प्रदत्तमस्ति भवन्तः तद्ध्यानेन पश्यन्तु। नवत्रिंशत् प्रश्ने उच्यते इदानीं द्विगुणितांशानां ज्या कोटिच्यादिकं साध्यते ज्या द्वि अ समो भवति ज्या तत्र आ यदि आ इत्यनेन योज्यते तदा ज्या आ कोज्या आ इत्यत्र कोज्या योज्यते आ ज्या आ समो भवति द्वि ज्या आ कोज्या आ। अतः यदि द्वि आ समो भवति ई तदा ज्या ई समो भविष्यति द्वि ज्या इत्यत्र ई यदा द्विधा विभज्यते कोज्या ई यदा द्विधा विभज्यते। एतत् सर्वमपि गणितीयस्वरूपं भवन्तः पश्यन्तु। द्विगुणितांशानां ज्या कोटिज्या साधनार्थं क्षेत्रं कल्पताम् क क प कोणः बि अ केन्द्रं मत्वा क प व्यासार्धेन वृत्तं विरच्य क क रेखा ओ पाली बिन्दु पर्यन्तं वर्धनीया ओ प प क रेखा च कार्या तथा के क रेखोपरि पबिन्दोः पानालम्बश्च कार्या स च ट परिधि बिन्दु पर्यन्तं वर्धनीयः। अत्र एतद् वृत्तं दृष्ट्वा भवन्तः सर्वम् अवगन्तुं शक्नुवन्ति। एवमेव चत्वारिंशत् प्रश्ने पूर्वसिद्धान्तानुसारेण द्विज्या इत्यस्य स्वरूपं दत्तमस्ति अतः रूपव्यासे यदीयं तथा त्रिज्याव्यासे कियत् लब्धा चापात्मिका तत्स्वरूपम् अत्र उपपन्नं भवति। अतः उपपन्नं क्रमोत्क्रमज्या कृतियोगमूलाद्दलं तदर्धांशकस्सिञ्जिनीवा इति भास्करीपद्यम् अवलोकनीयम्। त्रिज्याकृतिषु घातात् त्रिज्याकृतिवर्गपञ्चघातस्य मूलो नादष्टभृतान्मूलं
षट्त्रिंशत् दंशजया सप्तचत्वारिंशत् प्रश्ने वयं पश्यामः अथ क्षेत्र युक्ता याष्टा दशांशज्या साध्यते रे च दश क्षेत्रं निर्माय चत्वारि दश क्षेत्रं निर्माय येन वाकाकोणौ प्रत्येकम् अकोणा द्विगुणौ भवतः तदा अशीत्यधिकं शतम् अंशः अ व क तत्समो भवति आ द्वि अ द्वि अ अर्थात् पञ्च अ येन अ इत्यस्य षड्त्रिंशत् अंशात्मको मानो भवति अतः यदि वाकारेखोपरि अडालम्बः तदा पूर्णः अ व इत्यत्र अष्टदशात्मको अंशो भविष्यति एतत् स्वरूपं भवन्तः पश्यन्तु क्षेत्रस्य अस्य इति कर्तव्यतायां वाक आपासमः यत्र आवारेखायां पातादृशः बिन्दु येन आवा वाप आपावर्गेण समः कल्प्यताम् आवा रसमः आपा यसमः तदा र या वर्गस्य समो भविष्यति अर्थात् एतस्य स्वरूपम् ईदृशं भविष्यति अष्टचत्वारिंशत् प्रश्ने अष्टादश अंशानां ज्या साध्यते प्रकारान्तरेण कल्पताम् अष्टादश अंशस्य मानम् आयेन द्विगुणित द्वि अ तत्र षड्त्रिंशत् अंशानां त्रि अ चतुष्पञ्चाशत् अंशानाम् अतः द्वि अ इत्यस्य समो भवति नवत्यंशमानम् एवम् अस्य गणितं गणितीयस्वरूपम् अत्र क्रमशः भवन्तः द्रष्टुं शक्नुवन्ति अत एव ज्या इत्यस्य स्वरूपम् एतत् अतः द्वि ज्या आ को ज्या एतस्य स्वरूपम् अथवा चत्वारि को ज्या या इत्यस्य स्वरूपम् एतत् सर्वं भवन्तः दृष्ट्वा शून्ये गुणके जाते खमित्यनेनात्र सूत्रेण एतत् सर्वं साधयितुं शक्नुवन्ति भवन्तः अत्र ज्या आघन धनात्मिका तेन ज्या इत्यस्य स्वरूपम् एतादृशं भविष्यति अत्रैव अनुपातेन यदि रूपव्यासार्ध इयं ज्या तदा त्रिज्या व्यासार्धे कियत् लब्धा अष्टादशांशज्या तत्स्वरूपम् एतादृशम् अत्र भास्कराचार्यस्य एतत् पद्यम् अस्माभिः अवलोकनीयं त्रिज्याकृतिषु घातान् मूलं त्रिज्योनितं चतुर्भक्तम् अष्टादशभागानां जीवास्पष्टा भवेत्येवम् अत्र विशेषसिद्धान्ताः ज्या आ इत्यत्र वा योज्यते तत्समो भवति ज्या आ को ज्या वा इत्यत्र यदा ज्या वा को ज्या वा योज्यते तथा ज्या वा इत्यस्य स्वरूपम् एतादृशम् अत्र अनयोः स्वरूपयोः योगे अन्तरे च कृते ज्या आवा तत्र योज्यते ज्या तत्र आवा तत्समो भवति द्वि ज्या आ को ज्या वा एतत् सर्वं भवन्तः गणितीयस्वरूपम् अत्र अनयोः रूपो अनयो अपि गणितीयस्वरूपं द्रष्टुं शक्नुवन्ति साधितेषु एषु त्रिहरे दत्ते एते चापीया भवन्ति तेनात्र विशेषोक्तं पद्ये उपपन्ने चापविश्लेषयोगार्थ जीवे कोटिज्याकाहते मिथः त्रिज्योद्धृते द्विघ्नौ चापज्या वियतु हि युतिः चापविश्लेषयोगार्थ जयोः कोटिज्ययोः हतिः द्विगुणा त्रिगुणात्ता च कोटिज्या वियुतिः युतिः भो छात्राः अत्र क्षेत्रगता वासना उत्पद्यते इयं संस्था एक समकोणान्तर्गता अस्ति यथा अत्र क्षेत्रे भवन्तः पश्यन्तु तस्य कल्पते आओ का कोणः समः भवति क तथा डाओ आ समः भवति ड काओ डा कोणम् ओ ई रेखया अर्धीकृत्य ओ ई रेखायां कोऽपि पबिन्दुं नीत्वा उ ई रेखाया उपरि कूपर लम्बः कार्यः यश्च ओ का ओड रेखायां कू र बिन्दौ मिलति ओ आ रेखोपरि प ल कम र न लम्बः कर्तव्यः तथा च र बिन्दोः प ल कुम रेखेः उपरि र स ट लम्बः कर्तव्यः यश्च ते रेखे स ट बिन्दोः क्रमशो मिलतः यतः कोणः डा ओ का समो भवति क ड तथा कोणः डा ओ ई कोणः ई ओ का प्रत्येकम् एतत् स्वरूपं निर्माणं करोति एते सिद्धान्ताः उपर्युक्ताः ये कथिताः ये भवद्भिः द्रष्टव्याः सन्ति गणितीयं कार्यं यत् सर्वम् उपपन्नमस्ति ते सर्वेऽपि सिद्धान्ताः परमोपयोगिनः अतः ते एतत् सम्बन्धीयप्रश्नानाम् उत्तरेण विशेषतः अभ्यसनीयाः अभ्यासेन एतत् सर्वं सरलं भविष्यति अत्र पदार्थयोः योगान्तरं वा भिन्नपदार्थयोः घातरूपे परिवर्तितं भवति अग्रे पश्यामः त्रिभुजकोणान् आश्रित्य त्रिकोणमितिकविशेषचमत्काराः आ वा का त्रिभुजे कोणः अ इत्यत्र योज्यते कोणः वा
तत्र योज्यते कोण क तदा प्राप्यते असीत अधिक शतांशम अतः इत्यत्र योज्यते का तत्सम भवति ज्या एतस्य स्वरूपम एतादृशम इस प का इत्यस्य स्वरूपम एतादृशम ज्या का एतस्य स्वरूपम एतादृशम पुनः तद गणितीयं कार्यं भवन्तः पश्यन्तु ज्या कोज्या इस्पा एतेषां समेषां अत्र रूपं प्रदत्तमस्ति यदि आवा का एते त्रयेषां योजनं क्रियते तदा असीति अधिक शतांशा प्राप्यन्ते तदा ज्या द्वि आ तत्र योज्यते ज्या द्विवा तत्र योज्यते ज्या द्वि क तत्र प्राप्यते चत्वारि ज्या आ ज्या वा ज्या का एतत् ज्या द्वि आ इत्यत्र योज्यते ज्या द्विवा तत्र योज्यते ज्या द्वि का तत्र समो भवति द्वि ज्या आवा को ज्या आवा एतत् सर्वं स्वरूपं भवन्तः पश्यन्तु यदि त्रयः कोणाः एतादृशाः भवन्ति यत्तेषां योगः अशीति अधिक शतांशः भवन्ति तदानीम् एकं चमत्कारकरः विषयः द्रष्टव्यः भवन्ति यथा अत्र कानिचित् उदाहरणानि प्रकाश्यन्ते यदि आवाक समो भवति अष्ट शताधिकं सहस्रं तदा ज्या द्वि आ इत्यत्र योज्यते ज्या द्वि वा तत्र योज्यते ज्या द्वि क समो भवति चत्वारि ज्या आ ज्या वा ज्या का इति साध्यता तर्हि ज्या द्वि आ इत्यत्र योज्यते ज्या द्वि वा तत्र योज्यते ज्या द्वि का समो भविष्यति द्वि ज्या आ वा को ज्या आ वा तत्र योज्यते द्वि ज्या का को ज्या का यतः आवा का इत्यस्य मानम् एतत् अतः अतैव ज्या इत्यस्य एतत् को ज्या इत्यस्य एतत् अतः ज्या द्वि इत्यस्य स्वरूपम् एतत् भविष्यति तत्र यदि आवा का इत्यस्य मानम् अशीत्यधिक शतांशं तदा कोज्या आ इत्यत्र कोज्या वा योज्यते कोज्या का योज्यते तत्स्वरूपम् एतत् भविष्यति तत्साधनीयमस्ति तर्हि कोज्या आ इत्यत्र कोज्या वा कोज्या का इति योज्यते तत् इदानीम् एतत् स्वरूपं समक्षे भवताम् आगमिष्यति तद् भवन्तः द्रष्टुं शक्नुवन्ति अत एव पूर्वपक्षः कोज्या आ इत्यत्र योज्यते कोज्या वा कोज्या का तदा द्विकोज्या वर्गः आ इति द्विधा विभज्यते एकः यदा द्विधा युज्यते कोज्या आ इति द्विधा विभज्यते ज्या यदि का वा इति द्विधा विभज्यते तत्र द्विकोज्या द्विकोज्या द्विकोज्यानां द्विकोज्या आ इत्यस्य अर्धभागः यः स्वरूपः अत्र भवतां समक्षे प्रदर्शितः सः भवता द्रष्टव्यः यदि आ वा का एतेषां योगः अशीत्यधिकं शतांशः भवति तदा ज्या वर्गस्य आ इत्यत्र ज्या वर्ग वा इति योज्यते तथा च ज्या वर्गे का इति योज्यते तदा द्वि इत्यत्र द्वियोज्यने सति कोज्या आ कोज्या वा कोज्या का इति साधनीयमस्ति कल्प्यते सा समो ज्या द्वि अ तत्र योज्यते ज्या वर्ग वा तदा तत्र योज्यते ज्या वर्ग क येन द्वि स द्वि ज्या वर्ग अ योज्यते एक कोज्या द्वि वा तत्र योज्यते एक कोज्या द्वि क तर्हि एतत् स्वरूपम् आगमिष्यति यदि आवा का यो इत्येषां योगः अशीति अधिक शतांशो भवति तदा इस्पा आ इस्पा वा इस्पा का इत्येषां योगः अपि इस्पा असम सम भविष्यति तर्हि इस्पा वा इस्पा का इति साधनीयमस्ति यतः इस्पा आ वा समो भवति इस्पा अर्थात् अशीति अधिक शतांशानां तत्र इस्पा का एतत् स्वरूपम् आयाति अतः इस्पा अ इत्यत्र योज्यते इस्पा वा तत्समो भविष्यति इस्पा का इस्पा आ इस्पा वा इस्पा का अत्र सर्वं द्रष्टव्यं यदि या इत्यत्र का योज्यते न हि योज्यते तदा या की न तदा एतत् स्वरूपं समक्षे निर्मितं भवति कल्पितां या समो भवति इस्पा अ का समो भवति इस्पा वा नि समो भवति इस्पा क तथा इस्पा अ तत्र युक्तं भवति इस्पा वा तत्र योज्यते इस्पा क तत्समो भवति इस्पा अ इस्पा वा इस्पा क तत्स्वरूपम् एतादृशं समक्षे भवताम् आयाति अत्र विशेषाः सिद्धान्तः अपि द्रष्टव्यः यदि द्वि आ इत्यस्य स्थाने अकल्प्यते तदा आ इत्यस्य स्थाने आ यदि द्विधा विभज्यते अतः पूर्वोक्तिनियमानुसारेण ज्या आ समो भवति द्विज्या आ यदि द्विधा विभज्यते कोज्या अपि यदि द्विधा विभज्यते कोज्या आ समो भवति कोज्या वर्गः आ इत्यस्य द्विधा विभाजनं तदा ज्या वर्गः भवति आ इत्यस्य द्विधा विभजने सति तदा कोज्या अपि कोज्या वर्गोऽपि भवति आ इति द्विधा विभज्यते
तद् गणतीयं स्वरूपं भवन्तः इदानीं द्रष्टुं शक्नुवन्ति। तत्र अकोण संबंधेन आयदि द्विधा द्विधा विभज्यते कोणज्याकोटे ज्यादीनां विचारः कथं भवति अत्र दत्तमस्ति। द्विज्यायाः ज्यावर्गस्य ज्यावर्गस्य एतेषां समेषां प्रथमः द्वयोः योगेन पश्चात् इत्यत्र संशोध्यते जाते स्वरूपे यः स्वरूपः समागच्छति तद् भवन्तः द्रष्टुं शक्नुवन्ति। तत्र स्पर्श आसंबंधेन आयदि द्विधा विभज्यते कोणस्य स्पर्शादीनि अत्र साधनीयानि सन्ति। स्प अ अत्र दत्तमस्ति तदनुगुणम् अग्रे सर्वं साधनीयं भवति। इदानीं वयं सारांशेन यत्किमपि पठितवन्तः तत् पुनः स्मरामः। कस्यचिदपि जीवायाः सरलकोणज्ञानाय केचन नियमाः अत्र प्रतिपादिताः सन्ति। तान् नियमान् ज्ञात्वा वयं सरलकोणान् ज्ञातुं शक्नुमः। तद्वदेव वयं ज्ञातवन्तः सरलस्पर्शरेखाबलेन सर्वमपि गणितीयविधानमत्र प्रतिपादितमस्ति। तर्हि तेषां गणितीयविधानानां माध्यमेन वयं तदपि साधयितुं शक्नुमः। ज्ञातस्पर्शरेखायाः सार्वत्रिकोपकरणज्ञानहेतवे बहवः पक्षाः तत्र सन्ति। तर्हि बहूनां पक्षानाम् अत्र विचारोऽपि कृतमस्ति। तर्हि तेषां परिज्ञानमपि वयं कर्तुं शक्नुमः। त्रिगुणांशानां त्रिगुणितांशानां ज्याकोटिज्यादीनामपि आनयनं कथं भवति, ज्यासाधनं कोटिज्यासाधनं कथं भवति इत्यपि वयं ज्ञातवन्तः। स्थाने स्थाने विशेषाः सिद्धान्ताः भास्कराचार्योक्ताः कमलाकरोक्ताः अपि अस्माभिः पठिताः। अतः मन्ये अनेन पाठेन भवन्तः अभ्यासेन सम्यक् ज्ञानं प्राप्स्यन्ति। धन्यवादाः, शुभकामनाः।